ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च
नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय
नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च
ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च
ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयो भवे च
नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय। नमः शम्भवे च मयो भवे च। नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च। ॐ नमो भगवते रुद्राय।
नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च ॐ नमो भगवते रुद्राय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवधराय च